ओ योऽन्तः प्रविश्य मम वाचमिमां प्रसुप्ताम् सञ्जीवयत्यखिल शक्तिधरः स्वधाम्ना अन्यांश्च हस्तचरणश्रवणत्वगादीन् प्राणान्नमो भगवते पुरुषाय तुभ्यम् अनन्याश्चिन्तयन्तो माम् ये जनाः पर्युपासते तेषाम् नित्याभियुक्तानाम् योगक्षेमं वहाम्यहम्। सदाशिवसमारम्भाम् शङ्कराचार्यमध्यमाम् अस्मदाचार्यपर्यन्ताम् वन्दे गुरुपरम्पराम्। गुरुर्ब्रह्मा गुरुर्विष्णुः गुरुर्देवो महेश्वरः गुरुः साक्षात् परं ब्रह्म तस्मै श्री गुरवे नमः। ओम शान्तिः शान्तिः शान्तिः। परमश्रद्धेयाः परमपूज्याः प्रातस्मरणीयाः अस्माकं सर्वेषां समाराधकाः प्रथमज्योतिर्लिङ्गाः भगवन्तः श्री सोमनाथचरणाः, भगवन्तः पुराणपुरुषोत्तमाः, अस्माकं सद्गुरवः पूज्याः गुरवः तथा च शास्त्रप्रणयिनः विद्याव्यासङ्गिनः श्रवणभक्तिनिष्ठाः सद्ग्रन्थपरायणाः नैष्ठिकाः भवन्तः सर्वेऽपि सज्जनाः स्वजनाश्च। भगवतः पुराणपुरुषोत्तमस्य परमया करुणया विभोर्वात्सल्येन च अद्य पुनरेकवारमस्माभिः भाद्रपदमासे शुक्लपक्षे तृतीयायां सोमवासरे एतदनुसारं सेप्टेम्बर् मासस्य 18 दिनाङ्के 23-उत्तर-2000तमे वर्षे विद्याव्यासङ्गं कर्तुं शास्त्रचर्चां कर्तुं भगवत्पादानां वाणीं गातुं श्रोतुं च अवसरः सम्प्राप्तः। इदमस्ति अस्माकं समेषां परमं सौभाग्यम्। अत्रावसरे भवत्सु विराजमानं परमात्मानं नत्वा भवतां समेषां स्वागतं च कृत्वा पुनरेकवारं मङ्गलाचरणपूर्वकं वयं सद्ग्रन्थं सेवयामः। सर्ववेदान्तसिद्धान्तगोचरं तमगोचरं गोविन्दं परमानन्दं सद्गुरुं प्रणतोऽस्म्यहम्। एतस्य आत्मनः या व्यापकता अस्ति, यः साक्षिभावः अस्ति, यत् स्वरूपमस्ति तद्भगवत्पादाः प्रतिपादयन्ति। कोऽयमात्मा, आत्मनः स्वरूपम्, आत्मनः परिचयः, आत्मनः वैशिष्ट्यम्, आत्मनः प्राधान्यं किमस्ति तदत्र वर्णयन्ति। अस्यामेव परम्परायाम् अग्रिमः श्लोकः अस्माभिः अवलोक्यते, आस्वाद्यते च। जाग्रत्स्वप्नसुषुप्तिषु स्फुटतरम् योऽसौ समुज्जृम्भते प्रत्यग्रूपतया सदाहमहमित्यन्तः स्फुरन्नैकधा नानाकारविकारभागिन इमान् पश्यन्नहं धीमुखान् नित्यानन्दचिदात्मना स्फुरति तं विद्धि स्वमेतं हृदि। सूर्याश्वैर्मसजस्ततः स गुरवः शार्दूलविक्रीडितवृत्तमस्ति। अत्र आत्मनः स्वरूपानुसन्धाने भगवत्पादाः इमं पद्यं निरूपयन्ति। आदौ पदच्छेदः जाग्रत् स्वप्न सुसुप्तिषु स्फुटतरं यः असौ समुज्जृम्भते प्रत्यक् रूपतया सदा अहम् अहम् इति स्फुरन्
न एकधा नाना आकार विकार भागिनः इमान् पश्यन् अहन्धीमुखान् नित्य आनंद चिदात्मना स्फुरति तम विद्धि स्वम एतम हृदि इति पदच्छेदः। अत्र चर्चा तु सैव वर्तते। आत्मनः यानि चत्वारि विशेषणानि सन्ति। आत्मनः परिचयः देयः भवति चेत् तस्य चत्वारि विशेषणानि सन्ति। प्रथमं विशेषणमस्ति त्रिभिः शरीरैः भिन्नः वा त्रिभ्यः शरीरेभ्यः भिन्नः। अर्थात यह आत्मा स्थूल शरीरमपि नास्ति, सूक्ष्म शरीरमपि नास्ति, कारण शरीरमपि नास्ति इति प्रथमं विशेषणम् आत्मनः। द्वितीयं विशेषणमस्ति अयम् आत्मा पञ्चकोशातीतः अस्ति, अर्थात न वा पञ्चकोशः। एतस्य आत्मनः तृतीयं विशेषणमस्ति तिसॄणाम् अवस्थानाम् अयं साक्षी अस्ति इति तृतीयं विशेषणम्। चतुर्थं विशेषणमस्ति अयम् आत्मा सच्चिदानंद स्वरूपः अस्ति। चत्वारि विशेषणानि। प्रायः सर्वत्र यत्र आत्मनः चर्चा कृता वर्तते तत्र इमानि विशेषणानि समानरीत्या एव वर्णितानि सन्ति। भगवता वेदव्यासेन वर्णितानि विशेषणानि स्युः वा भगवत्पादैः वर्णितानि विशेषणानि स्युः, किन्तु तानि समानानि विशेषणानि सन्ति। इतोपि अधिकानि विशेषणानि भवन्ति वा भवितुमर्हन्ति, किन्तु अत्र चत्वारि विशेषणानि तु प्रायः भवन्ति एव। अत्र श्लोकेऽस्मिन्नपि तदेव पुनः वर्णितं दृढीकर्तुम्। अत्र वारं वारम् एकस्यैव विषयस्य भिन्नैः शब्दैः चर्चा कृता वर्तते इति न, अपि तु यद् दृढं कर्तव्यमस्ति तत् पुनः पुनः मुहुर्मुहुर् आगच्छति। अतः अत्र प्रथमचरणे तदेव उक्तं वर्तते यत् जाग्रत् स्वप्न सुषुप्तिषु स्फुटतरं यः असौ समुज्जृम्भते। अत्र समुज्जृम्भते इति क्रियापदं वर्तते। व्यक्तो भवति, अभिव्यक्तः भवति, आत्मा अभिव्यक्तः भवति। तर्हि प्रश्नः भवति आत्मा कुत्र अभिव्यक्तः भवति? तर्हि जाग्रदवस्थायां, स्वप्नावस्थायां, सुषुप्त्यवस्थायां स्फुटतरम् अयम् आत्मा स्फुटतरम् अर्थात स्पष्ट रूपेण अभिव्यक्तः भवति। एकापि अवस्था तादृशी नास्ति यस्याम् अवस्थायाम् आत्मनः सत्ता न स्यात्। कारणम् आत्मन् शब्दः अस्ति इत्यत्र आत्मन् इत्यस्य शब्दस्य एकः अर्थः एव भवति सत्ता। वायुपुराणे यद् लक्षणं प्रदत्तमस्ति यच्चाप्नोति यदा दत्ते यच्चाप्ति विषयानिह यच्चास्य सन्ततो भावः तस्मादात्मेति कीर्त्यते इति उक्तमस्ति। प्रसिद्धं पद्यं वर्तते। आत्मनः तत्र लक्षणं प्रदत्तमस्ति। तयत्र सर्वासु अवस्थासु एतस्य आत्मनः सत्ता भवति वा सर्वासु सत्तासु अयम् आत्मा अभिव्यक्तः भवति। प्रथमचरणस्य इदं तात्पर्यं वर्तते। जागृतावस्थायामपि तस्य सत्ता वर्तते, स च स्फुटतरः, स च अभिव्यक्तः, एवं च यः समुज्जृम्भते। तद्वत् स्वप्नावस्थायामपि जागृतावस्था नाम यत्र स्थूल शरीरस्यापि एवं च सूक्ष्म शरीरस्यापि अर्थात् ज्ञानेन्द्रियाणां कर्मेन्द्रियाणां यः व्यापारः अस्ति सः व्यापारः यत्र स्पष्टतया ज्ञातुम् अनुभवितुं शक्यते तादृशी अवस्था नाम जागृतावस्था। जागृतावस्थायां यत् श्रुतं यत् दृष्टं तत् प्रतिबिम्ब रूपेण पुनः यत्र प्रकटितं भवति सा स्वप्नावस्था। स्वप्नावस्थायां तदेव आगच्छति यदस्माभिः श्रुतमस्ति यदस्माभिः दृष्टमस्ति। कदाचित् कस्यचित् मनसि तादृशः भावः वा तादृशः कश्चित् अनुभवः भवति यद् मया यस्य विषये न दृष्टं यस्य विषये न श्रुतं तादृशं किमपि पुनः स्वप्नावस्थायाम् आगतं। तर्हि एतस्य समाधानं किम्? तर्हि तस्य समाधानमस्ति अस्माभिः कदाचित् अस्मिन् जन्मनि तद् न दृष्टमस्ति न श्रुतमस्ति, किन्तु पूर्वजन्मनां याः वासनाः सन्ति
तासां वासनानाम् आधारेण पुनः तद् अभिव्यक्तं भवति। एकः बालः अस्ति, स च बालः जलं दृष्ट्वा बिभेति, जलं दृष्ट्वा बिभेति। तर्हि प्रश्नः भवति, अनेन बालकेन बाल्यावस्थायां जलस्य न एकोऽपि तादृशः अनुभवः कृतः यस्मात् सः बिभेति। किन्तु तस्य कारणं तदस्ति, पूर्वजन्मसु कस्मिंश्चित् एकस्मिन् जन्मनि जलप्रभावात् सः भयभीतः जातः, स च संस्कारः तस्य मनसि स्थिरतां प्राप्नोति, तेन कारणेन सः अग्रिमजन्मनि अपि तत्प्रभावेण तस्मात् जलात् बिभेति। तर्हि यस्य यस्य अस्माभिः विचार्यते, बालः अस्ति वा शिशुः अस्ति, किन्तु एकस्मिन् कोणे दीपः प्रज्वालितः अस्ति, सः न जानाति यदयं दीपः, किन्तु तथापि तत्र गत्वा क्रीडनकमस्ति इति मत्वा सः शिशुः दीपं स्पृशति, पश्चात् सः ज्वलितः भवति, पश्चात् क्रन्दति, रुदति। एवं च सः जानाति यदत्र तु अग्निः अस्ति, अत्र स्पर्शः न कर्तव्यः, अत्र पीडा भवति। बाल्यावस्थायां न कोऽपि पाठयति न शिक्षयति, तथापि यदा बालकः स्व अनुभवात् शिक्षणं प्राप्नोति, पश्चात् कदापि स्वजीवने सः अग्निं न स्पृशति, सः जानाति अत्र हस्तक्षेपः न कर्तव्यः, नान्यथा पीडा भवति। नान्यथा जलं तु दूरे अस्ति, अग्निः दीपः निकटे अस्ति, किन्तु पूर्वजन्मनि सः कदाचित् दीपस्य अनुभवं न प्राप्तवान् इति कृत्वा अस्मिन् जन्मनि साक्षात् दीपं दृष्ट्वा तत्र हस्तस्पर्शं करोति। सः न जानाति यदत्र मम हस्तः गमिष्यति चेत् ज्वलितः भविष्यति, किन्तु सः स्पृशति। एवं च पश्चात् आजीवनं स च अनुभवः कार्यान्वितः भवति, पश्चात् कदापि तादृशं कर्म न करोति। किन्तु कस्मिंश्चित् एकस्मिन् जन्मनि वा पूर्वजन्मसु अस्माकं मृत्युः येन येन कारणेन जातं वर्तते, तस्मात् भयोत्पत्तिर्भवति। तस्य तस्य वस्तुनः भयम् अनुभूयते। तत्सर्वं पुनः अभिव्यक्तं भवति स्वप्नावस्थायाम् इति कृत्वा अत्र उक्तमस्ति यत् जागृतावस्थायाम् अपि यः अभिव्यक्तः भवति यस्य सत्ता अस्ति, स्वप्नावस्थायाम् अपि यस्य सत्ता अस्ति, अर्थात् स्वप्नावस्थायां कार्यं करोति तत् सूक्ष्म शरीरम्, जागृतावस्थायां कार्यं करोति तत् स्थूल शरीरं सूक्ष्म शरीरं च। स्वप्नावस्थायां कदापि स्थूल शरीरस्य किमपि प्रयोजनं न भवति। भवतु तत्र पतितमस्ति शरीरं, स्वपितमस्ति, किन्तु प्रभावः अधिकः वर्तते सूक्ष्म शरीरस्य। तृतीया अवस्था अस्ति सुषुप्त्यावस्था। तस्याम् अवस्थायामपि आत्मनः सत्ता भवति। मनुष्यः पूर्णां निद्रां लब्ध्वा यदा जागृतः भवति चेत् सः आनन्दस्य अनुभूतिं करोति। उत्तमा निद्रा जाता, इदानीम् अहं पूर्णतया स्वस्थताम् अनुभवामि। आयुर्वेदेऽपि उक्तं वर्तते अर्धरोगहरि निद्रा। शरीरे यदि रोगः अस्ति, एवं च यदि मनुष्यः पूर्णतया निद्रावस्थायाम् अनुभवं प्राप्नोति चेत् अर्धरोगः तु एवमेव नष्टः भवति। अर्धरोगहरि निद्रा। निद्रावस्थायां मनुष्यस्य सत्ता नास्ति, आत्मनः सत्ता अस्ति इति कृत्वा परमात्मा जानाति। जागृतावस्थायां यदि मनुष्यः रुग्णः अस्ति चेत् इत्थं कर्तव्यम् एतादृशं क्रियते चेत् शरीरं स्वस्थं भवति, अनेन उपायेन एतद् भविष्यति इति बहवः मार्गदर्शनमपि प्राप्नुवन्ति, यच्छन्ति। एवं च वयमपि नूतनान् प्रयोगान् कुर्मः इति कृत्वा शरीरे पूर्णतया स्वस्थता नागच्छति। किन्तु परमात्मना या व्यवस्था कल्पिता वर्तते तस्यां व्यवस्थायां निद्रावस्थायां न कश्चित् विक्षेपं करोति। अस्माकम् अपि विक्षेपः तत्र नास्ति इति कृत्वा रोगप्रतिकारात्मिका या शक्तिः भवति सा शक्तिः पूर्णतया तस्मिन् समये कार्यान्विता भवति इति कृत्वा तत्र स्वस्थता झटिति भवति।
परमात्मनः यद् गणितमस्ति तदुत्तममस्ति। अतः शरीरविज्ञाने निद्रावस्थायां परमात्मना वा शरीरस्य यानि अंगानि सन्ति, ये अवयवाः सन्ति, ते मिलित्वा एव कस्यचिद् एकस्य अवयवस्य, कस्यचिद् एकस्य स्थानस्य, कस्यचिद् एकस्य भागस्य यद् रुग्णत्वमस्ति, यद् रोगत्वमस्ति, तन्निवारणाय ताः सर्वाः अपि शक्तयः कार्यान्विताः भवन्ति। सर्वेपि अवयवाः, सर्वाण्यपि अंगानि, सर्वाः अपि शक्तयः तत्र स्थिराः भवन्ति। कारणं सम्पूर्णेऽस्मिन् शरीरे कुत्रचित् एकस्मिन् स्थाने अपि यदि पीडा अस्ति चेत् सम्पूर्णं शरीरमपि तत्रैव कार्यं करोति, तत्रैव अस्माकं ध्यानं वारं वारं गच्छति। किमर्थम्? नान्यथा एकस्य अङ्गस्य पीडा अस्ति तर्हि अन्येषाम् अङ्गानां तत्र किं दायित्वं, किं प्रयोजनं, का आवश्यकता? किमर्थं तानि अङ्गानि अपि विचारयन्ति यद् इदम् अङ्गम् इदानीं पीडितं वर्तते इति? सर्वेषामपि अङ्गानां परस्परं तादृशः सम्बन्धः अस्ति। तर्हि एकम् अङ्गं खिन्नं, भग्नं, रोगग्रस्तं, पीडितं च भवति चेत् सर्वाण्यपि अङ्गानि पुनः सर्वाः अपि शक्तयः, सर्वेपि अवयवाः पीडिताः भवन्ति। किन्तु एकस्य स्थानस्य पीडा अनुभूयते, सर्वेपि अवयवाः पीडिताः सन्ति इति वयं न आकलयामः। किन्तु निद्रावस्थायां ते सर्वेपि मिलित्वा शरीरं स्वस्थं भवेत् तदर्थं तादृशं किमपि कार्यं कुर्वन्ति ते। अतः निद्रावस्थायाम् अस्माकम् आत्मनः सत्ता अस्ति, किन्तु अस्माकं हस्तक्षेपः नास्ति। तत्र साक्षी आत्मा अस्ति। निद्रावस्थायां केन अङ्गेन, केन अवयवेन, कया शक्त्या किं कृतम् इति वयं न जानीमः, किन्तु तत्र कार्यं भवति। मिलित्वा ते सर्वेपि स्वस्थतां प्राप्नुवन्ति। अतः निद्रावस्थायामपि आत्मनः सत्ता अस्ति। आत्मा जानाति यत् सर्वेपि मिलित्वा कस्यचित् एकस्य भागस्य यः रोगः अस्ति, या पीडा अस्ति, यद् दुःखम् अस्ति, तन्निवारणाय सर्वेपि यतमानाः सन्ति इति आत्मा जानाति, किन्तु सः न वदति। साक्षिभावेन अस्ति इति कृत्वा आत्मा तु सदा सर्वदा सर्वं पश्यति। साक्षिभावेन इति शब्दः प्रयुक्तः अस्ति चेत् साक्षिभावेन केवलं द्रष्टव्यम् अस्ति। किं किं भवति तत्सर्वं द्रष्टव्यं, मध्ये हस्तक्षेपः न कर्तव्यः, किमपि वक्तुं तत्र अवसरः नास्ति। आत्मा किमपि न वदति, सर्वं पश्यति, सर्वं जानाति, किन्तु साक्षिभावेन पश्यति। तर्हि इदमेकं स्वरूपं वर्तते आत्मनः, यत् जागृतावस्थायां, निद्रावस्थायां, स्वप्नावस्थायां च, नाम एतासु अवस्थासु आत्मनः सत्ता अस्ति, एवं च आत्मा तत्र अभिव्यक्तः भवति। सर्वासु अवस्थासु आत्मा अभिव्यक्तः भवति इति प्रथमचरणस्य तात्पर्यम्। इदानीम् अग्रे प्रत्यगरूपतया सदाहमहमम् इत्यन्तः स्फुरन्नैकधा। प्रत्यगरूपतया सदाहमहममित्यन्तः स्फुरन्नैकधा। विविध प्रकारेण यस्य शब्दस्य पृष्ठे धा शब्द आगच्छति तस्य अर्थः भवति प्रकारः। द्विधा नाम द्विप्रकारात्मिकी चिंता वा द्विप्रकारात्मिका चिंता। नवधा तर्हि नवप्रकारात्मिका भक्तिः। नवधा, पंचधा, सप्तधा एवं प्रकारेण धा शब्दः पृष्ठे आगच्छति तर्हि धा इत्यस्य अर्थः अस्ति प्रकारः। तर्हि अत्र उक्तं प्रत्यगरूपतया सदाहमहमित्यन्तः स्फुरन्नैकधा। प्रत्यगरूपतया, प्रत्यग रूपं, तर्हि रूपं रूपं प्रतिरूपो बभूव एवं प्रकारेण यदस्ति तदत्र प्रत्यगरूपतया, प्रत्यगात्मतया सदा सर्वदा अहम् अहम् इति प्रकारेण अयं स्फुरितः भवति। एकधा, एकरूपेण, नाना अर्थात आकार विकार भागिनः इति रूप परिवर्तन सहितः अयम् आत्मा कदाचित् कदाचित् अहम् अहम् इति पदेन अभिव्यक्तः भवति। किं तात्पर्यम् एतस्य वाक्यस्य, एतस्य चरणस्य? तर्हि
वयं यदि तथा स्वपरिचयं दद्मः यद् बाल्यावस्थायाम् अहम् एतस्मिन् ग्रामे स्थित्वा प्राथमिकं शिक्षणं प्राप्तवान्, ततश्च अहम् एतत् माध्यमिकं शिक्षणम् एतस्मिन् स्थाने स्थित्वा प्राप्तवान् वा प्राप्तवती वा उच्च माध्यमिकं शिक्षणम् अत्र अहम् प्राप्तवान्, स्नातक पदवी मया लब्धा इतः, अनुस्नातक पदवी लब्धा इतः। एवं प्रकारेण यदा अहम् अत्र पठितवान्, अहम् अत्र गतवान्, अहम् बाल्यावस्थायाम् एतत् कृतवान्, इदानीम् अहम् एतत् करोमि, अहम् अत्र पठामि, अहम् अत्र पाठयामि, अहम् अत्र गच्छामि, एवं प्रकारेण तत्र विविधाः क्रियाः सन्ति, विविधानि स्थानानि सन्ति, विविधाः कालाः सन्ति, किन्तु एकमेव पदमस्ति, तत् पदं समानमस्ति सर्वेषु वाक्येषु अहम् इति। तर्हि परमात्मा अहम् अहम् इति पदेन अभिव्यक्तः भवति। अहम् बालकः आसम्, पश्चात् अहम् युवावस्थां प्राप्तवान्, इदानीम् अहम् कालक्रमेण प्रौढतां प्राप्नोमि वा प्रौढत्वं गच्छामि। तर्हि बाल्यावस्थायाम् अहम्, युवावस्थायाम् अहम्, कुमारावस्थायां वा तरुणावस्थायाम् अहम्, प्रौढावस्थायाम् अहम्, तत्र अवस्था परिवर्तनम् अस्ति, किन्तु एकः शब्दः सर्वत्र अस्ति, अहम् अहम्। तर्हि सः अहम् इति पदं कस्य वाचकः? आत्मनः वाचकः। आत्मा तेन रूपेण अभिव्यक्तः भवति। अवस्था भिन्ना वर्तते, परिस्थित्यः भिन्नाः सन्ति, स्थानानि भिन्नानि सन्ति। प्रातः काले अहम् गंगातटे आसम्, मध्याह्नकाले अहम् यमुनातटे आसम्। तर्हि तटपरिवर्तनं, कालपरिवर्तनम् अत्र जातम्। एकस्मिन् स्थाने गंगातटमासीत्, द्वितीये स्थाने यमुनातटमासीत्, कदाचित् प्रातःकाल आसीत्, कुत्रचित् मध्याह्नकाल आसीत्, किन्तु अहमिति पदं समानमासीत्। तर्हि अत्र उक्तमस्ति प्रत्यग्रूपतया सदाहमहमित्यन्तः स्फुरन्नैकधा। विविध प्रकारेण अहम् अहम् इति पदेन अयम् आत्मा अभिव्यक्तः भवति। अहम् अहम् इति पदेन यत्र यत्र नान्यथा वास्तविक रूपेण संस्कृत भाषा दृष्ट्या, भाव दृष्ट्या, अध्यात्म दृष्ट्या, पारमार्थिक दृष्ट्या अहम् इत्यस्य शब्दस्य प्रयोगं कर्तुं न शक्यते। कारणम् आत्मा न वदति, आत्मा पश्यति, किन्तु अत्र सर्वेषु वाक्येषु अहम् पदं समानं, पुनश्च तत्पदम् आत्मनः एव घोषणां करोति, आत्मनः प्रतिनिधित्वं करोति चेत् अहमिति पदं नोचितं, किन्तु अस्माकं व्यवहारे अस्ति। यथा कदाचित् परिचयः देयः भवति चेत् अहं तथा कथयामि यत् इदानीम् अहं वदामि, भवन्तः विचारयन्ति इदानीं वयं शृण्मः वा, इदानीम् अहं शृणोमि। यदि भवन्तः शृण्वन्ति चेत् भवन्तः वक्तुं प्रभवन्ति यत् इदानीम् अहं शृणोमि, अहं चिन्तनं करोमि, अहं चिन्तयामि। तर्हि प्रातः कालादारभ्य रात्रिकालं यावत् कः मनुष्यः किं करोति इति यदा स्वः परिचयं ददाति, दिनचर्यां च वर्णयति, तर्हि तत्र सर्वत्र अहम् इति पदम् अभिव्यक्तं भवति। प्रत्यग्रूपतया एकस्याम् एकस्यां क्रियायाम्, एकस्मिन् एकस्मिन् स्थाने एकस्य एकस्य पदार्थस्य अनुभवः यदा मनुष्यः प्रतिपादयति, तस्मिन् तस्मिन् समये तत्र अहम् इति पदम् आगच्छति। अहं प्रातः 5 वादने उत्तिष्ठामि, अहं दन्तधावनं करोमि, अहम् इदं करोमि, अहम् इदं करोमि, अहम् अत्र गच्छामि, अहं सन्ध्यां करोमि, अहम् उपासनां करोमि। तर्हि सर्वत्र अहमिति पदमस्ति। एतस्य अर्थः अस्ति तासु सर्वासु क्रियासु एकस्य आत्मनः सत्ता आसीत् इति कृत्वा सः आत्मा सर्वत्र अभिव्यक्तः भवति। अहमिति पदेन यः अभिव्यक्तः भवति सः आत्मा। अस्माभिः विचार्यते सोऽहम्, सोऽहम् नाम तद् अहम् पदम् अहमस्मि, किन्तु तद् अहम् पदम् एतस्य शरीरस्य वाचकः नास्ति, किन्तु एतस्मिन् शरीरे स्थितस्य आत्मनः वाचकः अस्ति। अस्माभिः तत्र दृष्टिः कर्तव्या इति कथनस्य तात्पर्यमस्ति। अतः स्फुरन्नैकधा विविध प्रकारेण अयं प्रस्फुटितः भवति, उपस्थितः भवति, अयम् आत्मा अस्ति। इदमात्मनः द्वितीयं स्वरूपम्। सर्वासु अवस्थासु वर्तते,
सर्वेषु कालेषु अस्ति। अतः द्वौ शब्दौ स्तः, सर्वत्र सर्वदा। तर्हि सर्वत्र इति शब्देन स्थानबाधः नास्ति, अर्थात् सर्वेषु स्थानेषु सर्वेपि देशाः, सर्वेषां देशानां प्रतिनिधित्वं करोति यः शब्दः, सः शब्दः अस्ति सर्वत्र। एवं च सर्वदा इति अव्ययपदेन अभिव्यक्तः भवति सर्वेपि कालाः, नाम भूतकालः, वर्तमानकालः, भविष्यकालः इति। सर्वत्र शब्दः स्थानवाचकः, देशवाचकः। सर्वेषु स्थानेषु नाम सर्वत्र, भूतले, अतले, वितले, तले, तलातले, महातले, रसातले वा स्थान विशेषत्वं सर्वत्र शब्देन। सर्वदा शब्देन कालबाधः नास्ति, नाम सर्वेषु कालेषु अहमस्मि इति कृत्वा हरिः सर्वत्र सर्वदा इति उक्तं। प्रसिद्धं वाक्यं, पौराणिकमिदं वाक्यं वर्तते। तर्हि एतस्य अर्थः अस्ति सर्वेषु स्थानेषु सर्वेषु कालेषु यस्य सत्ता अस्ति तादृशीरेव सत्ता अस्माकं शरीरे आत्मनः अपि वर्तते इति कृत्वा आत्मा सर्वत्र सर्वदा एतदपि वक्तुं शक्यते। आत्मनः यत् स्वरूपमस्ति तत् स्वरूपं यदि सिद्धं कर्तव्यमस्ति वा तत् स्वरूपं ज्ञेयमस्ति चेत् इदमेकं वाक्यं तत्र पर्याप्तं वर्तते। तथापि अत्र भगवत्पादाः विशेषतया इदं स्पष्टं कुर्वन्ति, नानाकार विकार भागिन इमान् पश्यन्नहं धीमुखान्। विविधाः आकाराः सन्ति, विविधाः विकाराः सन्ति। आकार नाम विविधानि शरीराणि, 84 लक्ष परिमिताः याः योनयः सन्ति तासां सर्वासामपि योनीनां भिन्नाः भिन्नाः आकाराः सन्ति। तेषु सर्वेषु शरीरेषु भिन्नाः भिन्नाः विकाराः सन्ति। किन्तु पश्यन्नहं धीमुखान्, तान् सर्वान् आकारान्, तान् सर्वान् विकारान् स च आत्मा अहंकार भावेन, कुत्रचित् बुद्धि भावेन, कुत्रचित् मनसः प्रभावेण सर्वं पश्यन् अहं धीमुखान्। अहम् इति अहंकारः, धी इति बुद्धिः, पश्यन् नाम पश्यति। सर्वेषु शरीरेषु, सर्वेषु आकारेषु, सर्वेषु विकारेषु अहंकार दृष्ट्या कुत्रचित् किमपि पश्यति, कुत्रचित् बुद्धि दृष्ट्या किमपि पश्यति, कुत्रचित् मनसः प्रभावेण किमपि पश्यति, विचारयति, चिन्तयति। पश्यन् आत्मा पश्य, अत्र पश्यन् इति यत् पदं प्रयुक्तमस्ति तद् आत्मनः विशेषणत्वरूपेण अत्र प्रतिपादितं वर्तते। आत्मा पश्यन् भगवद्गीतायाम् आगच्छति, पश्यन् शृण्वन् स्पृशन् जिघ्रन् नश्नन् गच्छन् स्वपन् श्वसन् प्रलपन् विसृजन् गृह्णन् उन्मिषन् निमिषन् अपि, सर्वाण्यपि क्रियापदानि वर्तमानकृदन्ते एव तत्र सन्ति। तर्हि अत्र पश्यन्, आत्मा पश्यन्, पश्यन् पश्यन् वर्तमानकृदन्तस्य यत्र प्रयोगः अस्ति तत्र स च प्रयोगे कश्चित् किमपि एकं पदं यदि तत्र प्रयुक्तमस्ति चेत् एकमेव पदं न स्वीकर्तव्यं, तत्पदं वारद्वयमस्ति इति स्वीकर्तव्यम्। खादन् खादन् गच्छति, महाकवि कालिदासः भोजरागने कथयति, खादन्न गच्छामि हसन्न जल्पे गतन्न शोचामि कृतन्न मन्ये द्वाभ्यां तृतीयो न भवामि राजन् किं कारणं भोज भवामि मूर्खा। एवं प्रकारेण महाकवि कालिदासः तत्र वर्णयति, कथयति, अहं मूर्खः नास्मि, किन्तु मूर्खस्य यानि चिह्नानि सन्ति, यानि लक्षणानि सन्ति, तानि सर्वाण्यपि लक्षणानि अत्र निरूपितानि सन्ति इति कृत्वा भोजः कथयति, यत् त्वं मूर्खः नासि इति अहं जानामि, किन्तु कः मूर्खः तद् ज्ञातुं मया अत्र सम्बोधनं कृतं। हे मूर्ख कालिदास, कुत्र गच्छसि, किं करोषि? पश्चात् कालिदासः कथयति, यद् अहम् एतद् न करोमि, एतद्वा एतादृशं यः करोति सः मूर्खः भवति, मया तु एतादृशं कदापि न कृतमस्ति, तर्हि किमर्थं मूर्खसम्बोधनं मह्यम् इति। भिन्नः प्रसङ्गः, किन्तु तत्र वर्तमानकृदन्तस्य पदानि सन्ति इति कृत्वा तत् स्मृतम्। अस्तु, नानाकार विकार भागिन इमान् पश्यन्नहं धीमुखान्। विविधाकारेण विविध विकार रूपेण पुनः अयम् अहंकारः, इयं बुद्धिः अभिव्यक्ता वा अभिव्यक्तः भवति।
आकार रूपेण विकार रूपेण यः प्रस्फुटितः भवति उपस्थितः भवति कदाचित् कुत्रचित् अहंकार रूपेण कदाचित् कदाचित् बुद्धि रूपेण। अत्र बुद्धि रूपेण नाम भवान् किं विचारयति, अहं धीहीनः अस्मि, मयि बुद्धिः नास्ति इति भवान् विचारयति। कश्चित् कथयति, हे दुर्बुद्धे, एतादृशं सम्बोधनं यदि विहितं चेत् अस्माभिः किं विचार्यते, किं मयि बुद्धिः नास्ति? तर्हि बुद्धि नास्ति इति यः पृच्छति तत्र अहंकारोऽपि व्यक्तः भवति, एवं च तत्र बुद्धिः अपि अभिव्यक्ता भवति। तर्हि तत्रापि आत्मनः तु उपस्थितिः वर्तते एव इति उक्तं वर्तते। आत्मनस्तु उपस्थितिः अस्ति, तेषु सर्वेषु स्थानेषु भागेषु कालेषु तस्य उपस्थितिः वर्तते। तर्हि एवं प्रकारेण तृतीयचरणे तदुक्तम्। अन्ते कथयति, नित्यानन्दचिदात्मना स्फुरति तं विद्धि स्वमेतं हृदि। यः आत्मा सच्चिदानन्दरूपेण प्रस्फुटितः भवति, उपस्थितः भवति, अयम् आत्मा स्वात्मरूपेण स्वहृदि एव अस्ति इति विद्धि। अत्र विज्ञाने लोट्लकारे मध्यम पुरुष एकवचने क्रियापदं प्रयुक्तं वर्तते। त्वं विद्धि, त्वं जानीहि, त्वया इदं ज्ञेयमेव भविष्यति। कोऽयम् आत्मा? तर्हि नित्यानन्दचिदात्मना सच्चिदानंद रूपेण यः अस्ति। सत् चित् आनंद इति त्रयः शब्दाः सन्ति। तत्र सत् इत्यस्य अर्थः अस्ति त्रिकालाबाधितं यदस्ति तत् सत्यम् अस्ति। अर्थात् त्रयाणामपि कालानां प्रभावः यस्मिन् न पतति स सत्यः वा तत् सत्यम्। सः सत्यः नाम आत्मा, सः सत्यः नाम परमात्मा, तत् सत्यम् त्रिकालाबाधितं यदस्ति। अर्थात् कालप्रभावः यस्मिन् नास्ति, कालप्रभावः नास्ति, तत् सत्यम्। चित् इत्यस्य अर्थः कृतः वर्तते ज्ञानस्वरूपः। आत्मा ज्ञानस्वरूपः अस्ति। आत्मा ज्ञानस्वरूपः अस्ति तद् वक्तुम् एकः एव शब्दः अस्ति, चित्। चित्तं भिन्नं, चित् भिन्नं। त्रिकालाबाधितं यदस्ति तत् सत्यं वा त्रिकालाबाधितः अस्ति सः सत्यः। नाम आत्मनि कालानां प्रभावः नास्ति। शरीरम् अस्ति चेदपि आत्मा अस्ति, शरीरं नास्ति चेदपि आत्मा अस्ति। अजो नित्यः शाश्वतोऽयं पुराणो न हन्यते हन्यमाने शरीरे, हन्यमाने शरीरेऽपि अयं नित्यः इति उक्तम् भगवद्गीतायाः भगवतः वचनम्। अतः स्वीकर्तव्यम्। शरीरं कदाचित् न भवति, आत्मा तु सर्वेषु कालेषु सर्वासु अवस्थासु सदा सर्वदा अस्ति, आत्मनः सत्ता अस्ति। अतः यद् आयुः परमात्मनः अस्ति तदेव आयुः आत्मनः अस्ति। परमात्मा प्राचीनः अस्ति, वृद्धः अस्ति, एवं च आत्मा तस्य पुत्रः अस्ति, अर्वाचीनः अस्ति इति नास्ति। समानत्वं वर्तते तत्र। अस्तु, सच्चित् आनन्दः। आनन्दः इत्यस्य अर्थः अस्ति सुखस्वरूपः। सदा सर्वदा पूर्णतया प्रसन्नावस्थायां यः भवति स आनन्दः अस्ति। तर्हि आत्मनः इदं स्वरूपं वर्तते। एतत् स्वरूपं ज्ञातुम् अस्माभिः यत्नः कर्तव्यः भवति, महापुरुषाणां कृपा प्राप्तव्या भवति, सद्ग्रन्थानाम् आराधना उपासना च कर्तव्या भवति, एवं च निदिध्यासनं कर्तव्यमस्ति। विविधाः उपायाः तदर्थं दर्शिताः सन्ति, किन्तु एतत् स्वरूपं ज्ञेयमस्ति। परमात्मा सदानन्दः अस्ति, जीवात्मा गुप्तानन्दः अस्ति इति कृत्वा अस्माकम् आनन्दः कदाचित् कदाचित् गुप्तः भवति, कदाचित् कदाचित् लुप्तः भवति, कदाचित् कदाचित् प्रस्फुटितः भवति। तस्य आनन्दस्य आविर्भावः कदाचित् भवति, तत् स्वरूपं वयं जानीमः। कदाचित् श्रीमद्भागवत महापुराणे प्रह्लादचरिते अयं प्रसङ्गः आगच्छति यत् प्रह्लादे तद् भक्तत्वं कीदृशमासीत्। कीदृशः भक्तः भगवन्तं स्मृत्वा कदाचित् रुदति, कदाचित् हसति, कदाचित् नृत्यति, कदाचित् अटति, कदाचित् भ्रमति, कदाचित् उपदिशति। एवं प्रकारेण विविधाः क्रियाः भवन्ति। तर्हि अस्मासु अपि यदि कदाचित् कदाचित् तादृशं भवति, कदाचित् रोदनम् आगच्छति, कदाचित् नृत्यं भवति, कदाचित् हास्यं भवति, कदाचित् पुलकितता भवति, कदाचित् प्रसन्नता भवति। एवं प्रकारेण या विविधाः याः अवस्थाः सन्ति तासु अवस्थासु अपि तस्य सत्ता वर्तते, किन्तु सः सदानन्दः अस्ति। आत्मनः स्वभावः अस्ति, सः सदा सर्वदा आनन्दे भवति।
सदा सर्वदा आनंदे भवति। किन्तु यदा जीवसंज्ञां प्राप्नोति चेत् जीवः कदाचित् म्लानमुखत्वं प्राप्नोति, कदाचित् प्रसन्नतां प्राप्नोति, कदाचित् खिन्नः भवति, कदाचित् व्यथितः भवति, कदाचित् उग्रः भवति, कदाचित् क्रुद्धः भवति। एतत् सर्वं कस्य भवति? एतत् सर्वं जीवस्य भवति, न तु आत्मनः। कालक्रमेण वयं तद् ज्ञातुं यदि अवसरः लभ्यते चेत् प्राप्ते काले कदाचित् विषयः तादृशः निर्गमिष्यति चेत् ज्ञातुं प्रभवामः यत् कदा जीवसंज्ञा भवति, कदा आत्मसंज्ञा भवति। यदा मायया बद्धः जीवः, अर्थात् जीवः यदा मायया बद्धः भवति तदानीम् एव सः खिन्नः भवति, दुःखी भवति, कष्टं प्राप्नोति, दुःखम् अनुभवति, वचनानि श्रुत्वा वा समाजस्य प्रभावं दृष्ट्वा म्लानमुखः भवति, प्रसन्नः भवति। अर्थात् सुखस्य साधनं बहिः अस्ति, एतादृशी यदा चित्तवृत्तिः भवति तदानीं जीवसंज्ञा अस्ति। किन्तु मम सुखस्य, मम प्रसन्नतायाः कारणं मयि एव वर्तते, मया बाह्यजगति तदर्थं न अटनीयं, न भ्रमणीयम्। एतादृशी यदा वृत्तिः भवति तदानीं सः आत्मसंज्ञां प्राप्नोति। अतः आत्मा तु सर्वेषु शरीरेषु वर्तते, जीवः अपि सर्वेषु शरीरेषु वर्तते, किन्तु कदा जीवसंज्ञा वर्तते, कदा आत्मसंज्ञा वर्तते इति तत्र निर्दिष्टं वर्तते। तर्हि अत्र उक्तं नित्यानन्दचिदात्मना स्फुरति, स्फुरति इति अत्र उक्तं वर्तते। प्रस्फुटितं भवति, प्रकटितं भवति, जागृतः भवति, उपस्थितः भवति, सच्चिदानन्दरूपेण सः उपस्थितः भवति वा स्फुरति। कदाचित् सत्यरूपेण, कदाचित् ज्ञानरूपेण, कदाचित् प्रसन्नतारूपेण, किन्तु सदा सर्वदा अस्ति। अतः स्वमेतं हृदि विद्धि, एतादृशः आत्मा तव हृदि एव वर्तते इति त्वं विद्धि। उक्तं वर्तते श्रीमद्भगवद्गीतायां पुनः, सर्वस्य चाहं हृदि सन्निविष्टो ईश्वरः सर्वभूतानां हृद्देशेऽर्जुन तिष्ठति। अत्र आत्मनः संकेतस्थानमपि दत्तम्, एवं च अत्र हृदि एव वर्तते, किन्तु स्वस्य हृदि एव अस्ति इति अत्र उक्तं। स्वम् एतं स्वस्वरूपानुसन्धाने अयम् आत्मा त्वयि एव अस्ति इति न, मयि एव अस्ति इति न, किन्तु मम हृदि एव अस्ति, तवापि हृदि एव अस्ति। एतस्य आत्मनः अत्र चर्चा भवति। एतस्य अर्थः किं भवति? कदाचित् यद्यदस्माकं निकटे अस्ति तदेव कदाचित् नावलोक्यते, यद् दूरमस्ति तदवलोक्यते। तर्हि एतादृशस्य आत्मनः अत्र स्वरूपं वर्णितं वर्तते। एतस्य आत्मनः वयम् उपासकाः। अतः भगवत्पादानां कृपाप्रसादेन अयम् आत्मबोधः, अयं भावः यदि स्थिरः भविष्यति चेत् इयम् एका अनुकम्पा भविष्यति इति धिया कालः सञ्जातः इति कृत्वा अयं जनः पुनः द्वाभ्यां श्लोकाभ्याम् अत्रैव विरामं प्राप्नोति। धर्मस्य विजयो भूयाद् अधर्मस्य पराभवः, प्राणिनां चैव सद्भावः भूयाद् विश्वस्य मङ्गलम्। सर्वे भवन्तु सुखिनः, सर्वे सन्तु निरामयाः, सर्वे भद्राणि पश्यन्तु, मा कश्चित् दुःखभाग् भवेत्। ओम शांति शांति शांति। ओम।